शुद्धोदकस्नानान्ते जलं समर्पयामि। ओं मधुपातादिताय ते मधुचरन्ति सिन्धवः मास्मिर्नः सन्तो तजः मधुजौरसुनः पिता मधुमानो अतुसूर्यः मार्गीर्गावं पुनः श्रीगशिवे शिवाय नमः। मधुस्नानमदवर्पयामि। ओं अपाकूढसमद्वयसगुं सूर्ये पदगन्धानान्ते आत्मनिजं जलं समर्पयामि। ओं पञ्चनद्याः सरस्वती त्रिसर्वोदरः सरस्वती तु पञ्चधासो देवो विगताहिन्दतमाञ्चम्भयं सुधान्यो धराजीः परासुवा असौ च ताम्रो अरुणौ तव गृहो सुमङ्गलः देशेन कुमुद्रा अभिनो चन्दनं प्रतिगृह्यतां कस्तूरी तिलकं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपास्त्रे परिवेष्टितं विगजते गोपालचूडामणि शिवस्वरतां बदला शिवाय नमः। चन्दनां लेपनं समर्पयामि। ओं अक्षन्निकरलं विराजय